श्री गुरुभ्यो नमः। भूषणसारः। श्री गुरुभ्यो नमः। भूषणसारः। लकारार्थ निर्णयः। अद्यतन तारिका जून 20, 2024। लकारार्थ निर्णयः। भूषणसारे आर्थिक ग्रंथे आर्थिकग्रन्थः नाम अर्थसंबंधी विचारात्मकः सः आर्थिकग्रन्थः। अत्र प्रथमं निरूपणं धात्वर्थनिर्णयः इति प्रथमं प्रकरणं। धात्वर्थ आख्यात सामान्यार्थयोः निरूपणम् इति। धात्वर्थः नाम धातोः अर्थः। धातुः कः इति जानीमः वयम्। आख्यातम् इत्युक्ते तिङ् प्रत्ययाः आख्यातम् इति उच्यन्ते। आख्यातार्थः इत्युक्ते तिङ् प्रत्ययानाम् अर्थः। आख्यातशब्दस्य वस्तुतः तिङ् प्रत्ययाः एव अर्थभूताः। कदाचित् आख्यातशब्देन तिङन्तशब्दाः ग्राह्याः। आख्यातमाख्यातेन क्रिया सातत्ये पचत भृज्यता पिबत खादता खादत मोदता इति अस्ति। खादत मोदता इति काचन क्रिया। यस्यां क्रियायां यस्मिन् एक्टिविटी मध्ये यस्मिन् पेर्फार्मेंस मध्ये यस्मिन् प्रोग्राम मध्ये खादत मोदत वांगो सापिडुंगो एंजॉय पन्नुंगो यूयम सर्वे खादत एल्लाम सापिडुंगो यूयम सर्वे मोदत जालिया इरुंगो इति यस्यां क्रियायाम् असकृत् उच्यते सा क्रिया खादत मोदता। तदर्थं प्रमाणं किम्? आख्यातम् आख्यातेन क्रिया सातत्ये। क्रियायाः सातत्यम् इत्युक्ते तस्मिन् प्रोग्राम मध्ये खादत खादत इति क्रिया असकृत् भवति, सततं भवति। मोदत मोदत इति कथनक्रिया असकृत् भवति। अतः खादत मोदता पचत भृज्यता इत्येवं रीत्या भवति। तत्र पश्यतु, आख्यातम् इति विद्यते, तत्र आख्यातान्तं ग्राह्यम्। एवञ्च एवं जागरणम् आवश्यकम्। एवञ्च आख्यातम् आख्यातेन क्रिया सातत्ये इति विद्यते। अत्र आख्यातार्थं नाम तिङ् प्रत्ययानाम् अर्थः। तिङ् प्रत्ययानां सामान्यार्थः। तिङ् प्रत्ययानां विशेषार्थनिर्णयः तावत् अनन्तरं भवति। तत् तावत् लकारार्थनिरूपणे भवति। अतः सामान्यार्थः इति उक्तम्। तर्हि लकाराणां विशिष्य आख्यातशब्देन पश्यन्तु, लकाराः सन्ति। लकारस्य आदेशाः एव तिङ् प्रत्ययाः। स्थानिप्रत्ययाः तावत् लकाराः एव। परन्तु आख्यातशब्देन लकाराः न गृह्यन्ते, न उच्यन्ते, अपि तु तिङ् प्रत्ययाः आदेशाः एव उच्यन्ते। अतः अत्र आख्यातसामान्यार्थः नाम तिङ् प्रत्ययानाम् अर्थः। विशेषार्थः कः इत्युक्ते लकाराणाम् अर्थः इति अस्माभिः ग्राह्यं। सामान्यार्थः उक्तः इति कृत्वा इदानीं विशेषार्थः निरूप्यते अस्मिन् प्रकरणे, लकारार्थनिर्णयप्रकरणे। प्रत्येकं 10 लकाराणाम् अर्थं निरूपयति। सर्वे जानन्ति लकाराः कति सन्ति इति। 10 सन्ति। 10 लकाराणाम् अपि पृथक् पृथक् अर्थाः। प्रत्येकं 10 लकाराणाम् अर्थं निरूपयति। कुत्र? अस्यां कारिकायां निरूपयति। कः निरूपयति? सः कौण्डभट्टः निरूपयति। वर्तमाने परोक्षे श्वोभाविनि अर्थे भविष्यति विद्यादौ प्रार्थनादौ च क्रमात् ज्ञेयाः लडादयः। षडर्थाः प्रथमं निर्दिष्टाः। वर्तमाने वर्तमानकालः एकः अर्थः।
परोक्षे परोक्षरूपः अर्थः परोक्षः नाम वर्तमानपरोक्षः वा भूतपरोक्षः अथवा भविष्यत्परोक्षः इति प्रश्ने तत्र परोक्षः भूतकालः अतः वर्तमानः कालः परोक्षः कालः भावी अर्थः तस्मिन् सप्तमी विभक्ति एकवचनं भाविनी अर्थे एवं च भावी कालः भविष्यत् कालः विद्यादौ विधिः इत्यादिः प्रार्थनादौ प्रार्थना इत्यादिः एवं षड् अर्थाः अत्र वर्तमानः नाम कालः परन्तु कालः तावत् पृथक् न तिष्ठति इति कारणात् क्रियया साकं वर्तमानकालस्य अन्वयः इदानीं पचति इत्युक्ते पचति इत्यत्र कः कालः प्रतीयते वर्तमानकालः परन्तु वर्तमानकालः किन्निष्ठः पाकक्रियानिष्ठः पाकव्यापारनिष्ठः एवञ्च वर्तमाने इत्युक्ते वर्तमानव्यापारे परोक्षव्यापारे स्वभाविनि व्यापारे भविष्यति व्यापारे विद्यादिव्यापारे प्रार्थनादिव्यापारे इत्युक्ते विधिः नाम विधित्वं प्रार्थनात्वं वर्तमानत्वम् इत्येतत् सर्वं कुत्र विद्यते कस्मिंश्चित् व्यापारे विद्यते वस्तुतः लकाराणाम् अर्थः तावत् कालः एव कालः तद्वत् विद्यादिः प्रार्थनादिः एते एव लकाराणाम् अर्थाः परन्तु ते अर्थाः पृथक् न तिष्ठन्ति अपि तु व्यापारे अन्वयन्ति जातं वा एवं च वर्तमाने अर्थे वर्तमानकालरूपे अर्थे इदानीं पश्यन्तु लडादयः इति अस्ति एवं च लट् आदयः लडादयः अथवा लट् आदयः इति सामान्यतया पदच्छेदः न तत्र विभज्य मया प्रदर्शितं परन्तु लट् आदिः येषां ते लडादयः लडादयः इति लकारसमुदायः निर्दिश्यते यस्मिन् समुदाये लट् आदिः विद्यते सः समुदायः लडादिः तर्हि कथं वक्तव्यं माहेश्वरसूत्रे अ इ उ ऋ ल ए ओ इति वर्णाः सन्ति किल तेनैव अज्वर्णक्रमेण लकाराः वक्तव्याः प्रथमं लकाराः द्वेधा सन्ति जानीमः टितः लकाराः ङितः लकाराः टितः लकाराः इत्युक्ते येषु लकारेषु टकारः इत् अस्ति ते लकाराः टितः येषु लकारेषु ङकारः इत् संज्ञकः अस्ति ते ङितः इति एवञ्च टित् वा भवतु ङित् वा भवतु माहेश्वरसूत्रे विद्यमान अज्वर्णानां क्रमेण योजनेन लकाराणां सिद्धिः भवति तर्हि ल आट् लट् ऐ उन् अ इ ल ईट् लिट् उन् ल ऊटु लुट् ऋकारः ऋलट् ऋलक् इति तत्र ल ऋट् लृट् ऋलक् इत्यत्र लकारं त्यजतु यतः अयं प्रथम लकारस्य लकारेण साकं योजने क्लेशः भवति अत्र सर्वत्र कः पूर्वः विद्यते लकारः तर्हि ल इति अज्वर्णस्य योजने क्लेशः भवति इति सः त्यज्यताम् तदनन्तरं कः वर्णः ए ओङ् इति एकारः ल ए ट लेट् ल ओट् लोट् तर्हि क्रमेण लट् लिट् लुट् लृट् लेट् लोट् इति षट् एते एव अत्र लडादयः इति निर्दिष्टाः तर्हि क्रमात्
तर्हि क्रमेण वयं वदामः लटि ननु एवं भवतु वर्तमाने अर्थे लट् लकारः परोक्षे अर्थे लिट् लकारः तर्हि परोक्षे भूते इति स्वीकर्तव्यं भूतपरोक्षं परोक्षे भूते लिट् श्वोभाविनि अर्थे लुट् भविष्यत्काले अर्थे लृट् तर्हि भविष्यत्कालः द्वेधा अस्ति सामान्यभविष्यत्कालः श्वस्तनभविष्यत्कालः इति एवं च श्वस्तनभविष्यत्कालरूपे अर्थे कः भवति लुट् भवति भविष्यत् सामान्ये कः भवति लृट् भवति तदनन्तरं ये कारः लेट् विद्यादौ तर्हि विधिः विद्याद्यर्थे विशिष्य वेदरूपे अर्थे विधिः इति वेदः यदि गृह्यते तर्हि वेदादिषु इति ग्राह्यं प्रार्थनादौ च प्रार्थना विधिनिमन्त्र अदिष्टसम्प्रश्न प्रार्थनेषु इति अस्ति किल अतः प्रार्थनादिषु अर्थेषु कः लोट् लकारः क्रमात् ज्ञेयाः लडादयः एवञ्च लडादयः क्रमात् ज्ञेयाः एतेषु अर्थेषु लडादयः वाचकाः ज्ञेयाः एते षट् अर्थाः वाच्याः लकारः लकाराः एते लकाराः वाचकाः ज्ञेयाः एवञ्च अनया कारिकया उभयोः मध्ये विद्यमान वाच्यवाचकरूपः सम्बन्धः ज्ञाप्यते एवञ्च अस्याः कारिकायाः पठनेन कीदृशशक्तिग्रहः कीदृशशक्तिज्ञानम् अस्माकं भवति इत्युक्ते लट् लकारस्य वर्तमानकालस्य च मध्ये सम्बन्धः लिट् लकारस्य परोक्षभूतकालस्य च मध्ये सम्बन्धः लुट् लकारस्य जायते किल एवं रीत्या द्रष्टव्यम् इदानीं व्याख्या लडादयः टितः कति सन्ति टितः लकारः षट् ते क्रमेण इत्युक्ते क्रमशः तत्र लट् लुट् इति न वक्तव्यं लट् लिट् लुट् इति तेनैव क्रमेण वाचकाः लकाराः ग्राह्याः अर्थः अपि अनेनैव क्रमेण येषु अर्थेषु द्रष्टव्याः इत्युक्ते चक्षुरिन्द्रियेण द्रष्टव्याः इति न अपि तु बुद्ध्या ग्राह्याः इति எல்லாம் பார்த்துக்கூடா அப்படின்னா ஒன்றும் காணும் சார்னு கண்ணால் சொல்லக்கூடாது புரிஞ்சுக்கணும்னு அர்த்தம் பார்த்துக்கணும் அப்படின்னா என்ன புரிஞ்சுக்கணும்னு அர்த்தம் द्रष्टव्या तथा हि पुनः तत्र विस्तरशः वदति वर्तमाने अर्थे लट् तावत् वाचकः भवति प्रमाणं किं वर्तमाने लट् इति सूत्रात् इति पञ्चमी सूत्रात् हेतौ पञ्चमी वर्तमानकाले अर्थे लट् लकारः विद्यते इति किं कारणत्वेन गृहीत्वा त्वया उच्यते इत्युक्ते वर्तमाने लट् इति सूत्रं हेतुत्वेन गृहीत्वा मया उच्यते भवतु तत्र सूत्रे वर्तमाने अर्थे इति उक्तं वर्तमानत्वं नाम किम् इत्युक्ते प्रारब्ध अपरिसमाप्तत्वं वर्तमानत्वं प्रारब्धः पश्यतु कः प्रारब्धः कालः प्रारब्धः अथवा व्यापारः प्रारब्धः व्यापारः एव यतः कालः आरब्धः वा न वा इति कोऽपि पृथक् ज्ञातुं न शक्नोति किमपि नास्ति केवलम् आकाशं दृष्ट्वा आम् प्रारब्धम् इति वक्तुं कोऽपि शक्नोति वा आम् आकाशं दृष्ट्वा आम् समाप्तम् इति वक्तुं शक्नोति वा किं दृष्ट्वा इत्युक्ते कञ्चन व्यापारं दृष्ट्वा एव वाचकः पाकालयं प्रविष्टः सः तावत् किञ्चित् चलनादिकं कृतवान् अथवा विकृत्यनुकूलव्यापारं कृतवान् तर्हि सः व्यापारः प्रारब्धः सः व्यापारः अपरिसमाप्तः एवञ्च प्रारब्धत्वं कुत्र विद्यते प्रारब्धः कः व्यापारः तस्मिन् व्यापारे किमस्ति प्रारब्धत्वं विद्यते एवञ्च तस्मिन् व्यापारे अपरिसमाप्तत्वं विद्यते तदेव किं वदामः वयं वर्तमानकालः यतः कालः तावत् अखण्डः अनुस्यूततया विद्यते
व्यापारम् आधारीकृत्य एव व्यापारः यदि आरब्धः तर्हि वर्तमानकालः आरब्धः, व्यापारपरिसमाप्तिपर्यन्तं वर्तमानकालः अस्ति इति लोकव्यवहारः। अवगतं वा? एवं च प्रारब्ध अपरिसमाप्तत्वं वर्तमानत्वम् इदम् एकं लक्षणम्। अथवा भूतभविष्यद्भिन्नत्वं वा वर्तमानत्वं। भूतकालः कः इति जानाति, भविष्यत्कालः किमिति जानाति, तदुभयभिन्नं यत् विद्यते तदेव वर्तमानत्वं, वर्तमानत्वं। तदर्थं दृष्टान्तं प्रदर्शयति। पचति इत्यादौ अधिश्रयणादि अधश्रयणान्ते मध्ये तत् अस्ति। कुत्र उदाहरणं पचति इति लट् प्रयोगः, पचति इत्यत्र लट् प्रयोगः। लट् प्रयोगः लट्लकारः कदा भवति? वर्तमानकाले भवति। वर्तमानकालः नाम कः? वर्तमानत्वं नाम किम् इति पृष्टे प्रारब्ध अपरिसमाप्तत्वं। तर्हि पचति इत्यत्र धातुः कः? पच्। तस्य अर्थः कः? पाकव्यापारः। पाकव्यापारे वर्तमानत्वं यदि विद्यते तदानीमेव लट्लकारः साधुः। वर्तमानत्वं विद्यते वा इति प्रश्ने आम्। कथं? तस्मिन् व्यापारे नाम व्यापारसमूहः, बहूनां व्यापाराणां समूहः एव एकः व्यापारः इति अस्माभिः उच्यते। गुणभूतैः अवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पित अभेदः क्रिया इति व्यपदिश्यते। क्रिया नाम का इति पृष्टे अवान्तरव्यापाराः बहवः सन्ति। बहूनाम् अवान्तरव्यापाराणां बुद्ध्या मेलनं भवति। मनुष्यः किं करोति? बहून् पश्यतु। पाचकः प्रथमं किं करोति? एकां स्थालिं प्रथमं तावत् तत्र चुल्लीं ज्वालयति। तदनन्तरम् एवञ्च चुल्लीज्वालनम् एका क्रिया, एकः व्यापारः, समाप्तः सः। तदनन्तरं किं करोति? स्थालीं चुल्युपरि निक्षिपति, समाप्तः सः व्यापारः। पुनः तण्डुलं गृहीत्वा तण्डुलान् क्षालयति, एकः व्यापारः समाप्तः। तत्र विद्यमानजलादिकं निस्सारयति, समाप्तः। स्थाल्यां तावत् जलं निक्षिपति, सः एकः व्यापारः, समाप्तः। यदा जले तत्र उष्ण बुद्बुदाः आगच्छन्ति तदानीम् एतत् तण्डुलान् सर्वान् अपि स्वीकृत्य तत्र निक्षिपति, सः बहवः व्यापाराः पृथक् पृथक् अवयवव्यापाराः सन्ति। मनुष्यः किं करोति? गुणभूतान् इत्युक्ते अङ्गभूतान् एतान् सर्वानपि व्यापारान् बुद्ध्या एकीकृत्य सर्वमपि एकः व्यापारः, सर्वोपि एकः व्यापारः पाकः। यद्यपि परस्परं भेदाः सन्ति तथापि अभेदः अस्ति इति स्वयमेव मनुष्यः निश्चिनोति। आरम्भः कः? पाकस्य आरम्भः कदा इत्युक्ते अधिश्रयणम् इत्युक्ते अधि नाम स्थाल्यां श्रयणं, पात्रस्य तावत् स्थापनम्। अधश्रयणं पात्रस्य तावत् चुल्याः उद्धृत्य अधः स्थापनम्। एतावत्पर्यन्तम् एकः व्यापारः इति मनुष्यः एव निश्चिनोति। गमनं गच्छति इत्युक्ते एकं पादम् उत्क्षिपति, तदनन्तरं पुरतः निक्षिपति। यदा पुरतः निक्षिपति तदानीं पश्चात्तनपादम् उत्क्षिपति, तदनन्तरं तावत् पुरतः निक्षिपति। पृथक् पृथक् व्यापारः। एतत् सर्वं स्वीकृत्य गच्छति, गमनम् इति वदति। एवम् अवगतं वा? अतः अधिश्रयणादि अधश्रयणान्तः कश्चन व्यापारसमूहः, तत्र तन्मध्ये इत्युक्ते पृथक् पृथक् व्यापारः न ग्राह्यः। तस्मिन् समुदाये बुद्ध्या यः समुदायः अङ्गीकृतः, तस्मिन् समुदाये किमस्ति? प्रारब्धत्वम् अस्ति। तस्मिन् समुदाये किमस्ति? अपरिसमाप्तत्वम् अस्ति। तर्हि तस्मिन् समुदाये किमस्ति? वर्तमानत्वम् अस्ति। वर्तमानत्वं कुत्र अस्ति? पृथक् पृथक् व्यापारेण समूहे वर्तमानत्वं विद्यते इति कृत्वा समूहबोधकः यः शब्दः कः? पच्चिति। पच्चिति। तस्मात् परत्र समूह पच् धात्वर्थ समूह व्यापारे वर्तमानत्वं विद्यते इति बोधयितुं लट् लकारः प्रयुज्यते पचति इति। अतः तत् उदाहरति।
पचति इत्यादौ अधिश्रयणाद् यधश्रयणान्ते मध्ये तदस्ति इति भवति लट् प्रयोगः साधुः। तदनन्तरम् आत्मा अस्ति पर्वताः सन्ति इत्यादौ तत्तत्कालिकानां राज्ञां क्रियायाः अनित्यत्वात् तद्विशिष्टस्य उत्पत्त्यादिकम् आदाय वर्तमानत्वम् ऊह्यम्। एकत्र यदि वर्तमानत्वं नाम प्रारब्ध अपरिसमाप्तत्वं किल, तर्हि पचति इत्यत्र पच् धातोः अर्थः पाकः। पाकव्यापारे प्रारब्धत्वं विद्यते, अपरिसमाप्तत्वं विद्यते, तर्हि लट्लकारस्य प्रयोगः साधुः। अङ्गीकरोमि। आत्मा अस्ति इति प्रयोगः, अथवा मास्तु पर्वताः सन्ति इति अस्ति। सन्ति इत्यत्र कः धातुः? अस् धातुः। अस् धातोः कः अर्थः? सत्ता अर्थः। सत्ता व्यापारः। तर्हि अस् सन्ति इत्यत्र यदि लट्लकारः साधुः वक्तव्यः तर्हि लट्लकारस्य यः अर्थः वर्तमानत्वं, किं तत् प्रारब्ध अपरिसमाप्तत्वं, तत् कुत्र स्यात्? अस्धात्वर्थव्यापारे सत्तायां स्यात्। अस्धात्वर्थव्यापारः सत्ता विद्यते किल, तत् पर्वते कथम् अस्ति इत्युक्ते बहोः कालात् प्रागेव आरब्धम्। इदानीम् अस्मिन् क्षणे अहं किं वदामि? पर्वताः सन्ति इति अहं वदामि। इत्युक्ते कदा? इदानीं जून् 20th 2024 मध्ये तावत् हिमालयपर्वतः अस्ति इति वदामि। तर्हि मम शब्दप्रयोगकाले एव हिमालयपर्वते सत्ताक्रिया आरब्धा वा? मम प्रयोगकाले एव तत्र सत्ताक्रिया अपरिसमाप्ता विद्यते। ननु बहोः कालात् पूर्वमेव सत्ताक्रिया आरब्धा, बहोः कालात् अनन्तरं तावत् सत्ताक्रिया परिसमाप्तिः भविष्यति प्रलयकाले। परन्तु मम प्रयोगकाले इदानीं यदा शब्दः प्रयुज्यते तस्मिन् काले तस्य शब्दस्य यः अर्थः, यदा धातुः प्रयुज्यते प्रयोगकाले तद्धात्वर्थव्यापारः यदि वर्तमानः तर्हि लट्लकारः। अवगतं वा? समं कालं प्रयोगसमकालीनव्यापारम् आधारीकृत्य एव अयं सर्वोपि व्यवहारः भवति। अवगतं वा? एवञ्च नित्यवस्तुविषये कथम् एतत् सर्वं भवति इति प्रश्नः। अवगतं वा? प्रश्नः अवगतः वा? आत्मविषये आत्मा तावत् नित्यः। पर्वताः यद्यपि अनित्याः तथापि पूर्वमेव उद्भूताः। मम प्रयोगकाले एव प्रारब्धत्वम् अपरिसमाप्तत्वम् एव। तर्हि किं वा कथं वा प्रयोगस्य साधुत्वं? त्वया किं पचति इत्यादौ प्रयोगसाधुत्वं किम् आधारीकृत्य उक्तम् इत्युक्ते प्रारब्धत्वं विद्यते। अत्र कथम् इत्युक्ते सः वदति सत्यम्, एतेषु नित्यपदार्थेषु सत्ता नाम बहोः कालात् पूर्वमेव प्रारब्धा। सत्तायाः परिसमाप्तिः तावत् बहोः कालात् अनन्तरमेव भवति। तर्हि वर्तमानप्रयोगस्य लट्लकारप्रयोगस्य साधुत्वं वर्तमानत्वं विद्यते इति तत् लट्लकारस्य साधुत्वं कथं साधयितुं शक्यते इत्युक्ते सः वदति इदानीं तत्र पर्वताः सन्ति, आत्मा अस्ति इत्यादौ तावत् शब्दः यदा प्रयुज्यते तस्मिन् काले महान् कः विद्यते, श्रेष्ठः ज्येष्ठः कः विद्यते इति द्रष्टव्यं। कः विद्यते? राजा अस्ति। अवगतं वा? राजा अस्ति। राज्ञः राजनि यः व्यापारः विद्यते, कः व्यापारः? राजा अस्ति इति वयं वदामः किल। एवञ्च राज्ञी कः व्यापारः विद्यते? सत्ता व्यापारः। सा सत्ता कदा आरब्धा? राजा तावत् 30 वर्षेभ्यः प्राक् उद्भूतः। तर्हि राजनिष्ठ उत्पत्तिव्यापारस्य आरम्भः 30 वर्षेभ्यः पूर्वं, राजनिष्ठ उत्पत्तिव्यापारस्य समाप्तिः तावत् 30 वर्षेभ्यः अनन्तरम्। एवञ्च राजनिष्ठव्यापारः सत्ताव्यापारः प्रारब्धः अपरिसमाप्तः 30, तस्य वयः तावत् 60 इति स्वीक्रियताम्, 60 वयसवर्गे तावत्पर्यन्तं सत्ताव्यापारः अपरिसमाप्तः।
एवञ्च राजनि किं विद्यते राजनि इत्युक्ते राजनिष्ठसत्ताव्यापारे किं विद्यते प्रारब्ध अपरिसमाप्तं विद्यते किल तदेव प्रारब्ध अपरिसमाप्तत्वं तत् समकालीनपर्वतादिषु अस्माभिः आरोप्यते इत्युक्ते पर्वतनिष्ठसत्ता अपि राजनिष्ठसत्ता समकालीना 30 वर्षेभ्यः प्रारब्धा इतः परं 30 वर्षेभ्यः अनन्तरं 30 वर्षपर्यन्तं सा तिष्ठति सत्ता इति आदाय पर्वतनिष्ठसत्तायां किमस्ति प्रारब्ध अपरिसमाप्तत्वं विद्यते इति स्वीकृत्य तत्रापि लट्लकारप्रयोगः साधुः भवति एवं रीत्या आरोपं साक्षात् वस्तुतः न भवति आरोपम् आधारीकृत्य एव अयं व्यवहारः साधुत्वेन कल्पनीयः கொஞ்சம் क्लिष्टं தான் என்னடா அப்படி சொல்றாருன்னு इदानीं शब्द पंक्तिः अर्थम् आत्मा अस्ति पर्वताः सन्ति इत्यादौ तत्तत्कालिकाः राजानः कालिकानां राज्ञां क्रियायाः राजनिष्ठक्रिया का विद्यते सत्ताक्रिया तस्याः क्रियायाः अनित्यत्वात् तद्विशिष्ट उत्पत्त्यादिकमादाय तद्विशिष्ट राजविशिष्ट उत्पत्त्यादिकम् इत्युक्ते राजनिष्ठ उत्पत्तिमादाय राजनिष्ठ उत्पत्तिं राजा कदा उत्पद्यते उत्पन्नः 60 वर्षे 30 वर्षेभ्यः प्राक् तदादाय तद्विशिष्टस्य उत्पत्त्यादिकमादाय वर्तमानत्वम् ऊह्यम् अस्माभिः ऊह्यः वर्तमानकालः एवञ्च किमर्थम् एवम् उच्यते इत्युक्ते सर्वत्र शास्त्रेषु एवं क्लेशः भवति एकस्य लक्षणम् एते अङ्गीकुर्वन्ति एकेन प्रकारेण एकं लक्षणम् अङ्गीकुर्वन्ति तत् लक्षणं यदि कुत्रचित् अनन्वितं भवति तर्हि तस्य परिष्कारः एवं रीत्या ஏன்னா வர்த்தமான காலத்துக்கு நீ அந்த அர்த்தத்தை ஒத்துக்குவே அது இங்கே அனன்வைத்தமாகவே நீ இது மாதிரி பண்ணமாட்டான் நிர்வாகம்னு பேர் என்னது கதஞ்சித் நிர்வாகா எப்படியோ சமாளிச்சிட்டான் சார் சொல்கிறானா இல்லையா அதான் கதஞ்சித் நிர்வாகா இதுக்கெல்லாம் उक्तं हि भाष्ये एवञ्च आरोपः भवति इत्यत्र भाष्यं किमपि प्रमाणं विद्यते वा स्वयमेव कौण्डभट्टः कथयति वा अथवा अस्माकं भट्टोजिदीक्षितः वदति वा इति पृष्ठे वदति इह भूतभविष्यद्वर्तमानानां राज्ञां क्रियाः तिष्ठतेः अधिकरणं पर्वताः तिष्ठन्ति इति पर्वताः तिष्ठन्ति इत्यत्र स्थितिक्रियाः अधिकरणं कश्चन कालः कः कालः वर्तमानकालः क्रियायाः अधिकरणं विद्यते किल सर्वत्र क्रियायाः अधिकरणद्वयम् एकस्मिन् देशे एकस्मिन् काले एव क्रिया भवति क्रिया कुत्र भवति इत्युक्ते वस्तुनिष्ठा क्रिया देशनिष्ठा क्रिया कालनिष्ठा क्रिया इदानीं पचति इत्युक्ते पाकक्रिया कुत्र अस्ति पाचके विद्यते एवञ्च वस्तुनिष्ठा कालनिष्ठा इत्युक्ते वर्तमानकालः एव पाकव्यापारस्य आधारः महानसे पचति महानसः एव क्रियायाः आधारः एवञ्च देशः कालः वस्तु इति त्रिविध परिच्छेदकங்கள்னு பேருங்க மூணுக்குமே அது ஆதாரத்வேன பரிच्छेदकाः ஆதாரமாக இருந்து பரிच्छेदம் பண்ணும் அப்போ ராஜ்ஞாம் கிரியாः ராஜனிஷ்டக்ரியா एव पर्वतनिष्ठक्रियायाः आधारः पर्वतनिष्ठक्रिया वस्तुतः तावत् तत्र वर्तमानत्वम् अनेन प्रकारेण किं स्थापनीयम् इति भाष्यं प्रमाणत्वेन इह भूतभविष्यद्वर्तमानानां राज्ञां क्रियाः तिष्ठतेः अधिकरणम् इति न केवलं तत् अपि तु अन्यदपि प्रमाणं वाक्यपदीयात् प्रदर्शयति परतः भिद्यते सर्वम् आत्मा तु न विकम्पते पर्वतादिस्थितिस्तस्मात् पररूपेण भिद्यते इति वाक्यपदीयं च सर्वं कथं विद्यते परतः विद्यते परनिष्ठकालम् आदाय एतन्निष्ठकालः तावत् भिद्यते परतः भिद्यते सर्वम् आत्मा तु न विकम्पते परन्तु वस्तुतः आत्मनि विकम्पः न भवति
आत्मा अस्ति इत्यपि वस्तुतः न वक्तुं शक्नुमः, आत्मा आसीत् इत्यपि वक्तुं न शक्नुमः, आत्मा भविष्यति इत्यपि। तर्हि किं कथं वक्तव्यम् इत्युक्ते बुद्ध्या एव स्वीकर्तव्यं, कालं त्यक्त्वा आत्मनिष्ठा सत्ता तावत्। वयं किं वदामः, अस्माकं विषये तावत् सत्तायाः वस्तु आधारः, दैशिकः आधारः, कालिकः आधारः। परन्तु नित्यपदार्थेषु तावत् वस्तुनिष्ठत्वेन स्वीकर्तुं शक्यते, तदपि न स्वीकुर्वन्ति कस्मिंश्चित् सन्दर्भे, तदपि त्यजन्ति। एवञ्च सत्ता इत्येव वदेयुः। एवञ्च देशः अपि त्यज्यते, कालः अपि त्यज्यते। आत्मा तु न विकम्पते, पर्वतादिस्थितिस्तस्मात् पर्वतादिस्थितिः तस्मात् कारणात् पर्वतादिस्थितिः, पर्वतः अपि किञ्चित् कालं नित्यपदार्थः, तस्य स्थितिः पररूपेण भिद्यते। पररूपेण इत्युक्ते परनिष्ठकालमादाय पर्वतादिनित्यपदार्थनिष्ठकालः भिद्यते। यदि राजा मृतः तर्हि पर्वतः आसीत् इत्येवं रीत्या वक्तव्यं। परन्तु भूतकाले भूतकाले क्लेशः नास्ति, वर्तमानकालप्रयोगनिर्वाहाय अयम् उपायः। एवं तम आसीत्, तमः आसीत् इति वदति, वेदे एव तम आसीत् इति विद्यते। तमः आसीत् न, इदानीमपि विद्यते तमः। तमः नाम अज्ञानम्, इदानीमपि विद्यते। यदि इदानीमपि विद्यते तर्हि भूतत्वं कथं? यदि भूतत्वं नास्ति तर्हि आसीत् इति प्रयोगः किं लङ् प्रयोगः कथम् इति प्रश्नः। तत्रापि अन्यनिष्ठक्रियामादाय तमः आसीत् इति। तुच्छेन अभ्यपिहितं यत् आसीत्, तुच्छः, तुच्छम् इत्युक्ते तत्र माया उच्यते। मायया पिहितं, अभ्यपिहितं, पिहितम्, आवृतं, पूर्णं विद्यते। यत् आसीत्, आसीत् न, इदानीमपि ब्रह्म केन आवृतं विद्यते? मायया आवृतं विद्यते। तर्हि आसीत् इति लङ् कथम्? अहमेकः प्रथमम् आसम् इति वदति, वेदे विद्यते। ब्रह्म एव प्रथमम् आसीत्, आसीत् न, इदानीमपि अस्ति। वर्तामि च भविष्यामि च एताः श्रुतयः, एतासु श्रुतिषु वर्तमानादिकालबोधकप्रत्ययानां साधुत्वनिर्वाहः कथम् इत्युक्ते तत्तत्कालिकपुरुषादिनिष्ठक्रियाभेदककालमादाय तच्च वर्तमानत्वादि लडादिभिः द्योत्यते। इदानीं वस्तुतः इदानीम् अन्यः विचारः। पचति इत्यत्र पच् इति एकः भागः, ति इति एकः भागः। पच् इति धातुः, ति इति आख्यातम्। इदानीं एतावत्पर्यन्तं किम् उक्तं? पच् इति धातोः व्यापारः अर्थः, पाकव्यापारः अर्थः। ति इत्यस्य वर्तमानकालः अर्थः, ति इत्यस्य न लट्लकारस्य वर्तमानकालः अर्थः इति उक्तम्। इदानीं लट्लकारस्य वर्तमानकालः वाच्यार्थः भवति वा द्योत्यार्थः भवति वा इत्युक्ते लट् इति लकारः वर्तमानकालं साक्षात् स्वयमेव बोधयति वा अथवा अन्यद्वारा बोधयति वा इत्युक्ते न लट्लकारः प्रत्ययः, प्रत्ययानां साक्षात् अर्थबोधकत्वशक्तिः नास्ति इति वैयाकरणानां सिद्धान्तः। अतः लट्लकारः वर्तमानकालं तावत् द्योतयति, न तु तावत् साक्षात् बोधयति। तर्हि लट्लकारस्य द्योत्यार्थः एव वर्तमानकालः। लडादीनां द्योत्यादयः अर्थाः एव वर्तमानादयः अर्थाः। तर्हि द्योतनं हैलैट् कदा? हैलैट् इति स्वीकुर्मः, हैलैट् एव द्योतनं। द्योतनं कदा कर्तुं शक्नुमः इत्युक्ते एकस्मिन् ग्रन्थे पङ्क्तिः स्यात्। यदि पङ्क्तिः स्यात् तदानीमेव हैलैट् कर्तुं शक्नुमः। पङ्क्तिः एव यदि न स्यात् तर्हि हैलैट् न भवति। तर्हि लकाराः यदि द्योतकाः तर्हि तेषाम् अर्थानां वाचकः कः इति प्रश्ने धातुः एव वाचकः, प्रकृतिः। एवञ्च पच् धातोः एव पाकव्यापारः अपि अर्थः। पच् धातोः अपि सर्वेपि कालाः अर्थाः। पच् धातोः वर्तमानकालः, भविष्यत्कालः भूत्। इदानीं पुटे तावत् तत्र बह्व्यः पङ्क्तयः सन्ति, परन्तु मुख्या पङ्क्तिः अस्माभिः हैलैट् क्रियते। हैलैट् तावत् स्वयं पङ्क्तिं न उत्पादयति,
विद्यमानां पङ्क्तिं स्पष्टं बोधयति। यदि हैलैट् कुर्मः तर्हि अस्माकं दृष्टिः झटिति यद् हैलैट् कृतं तदेव स्वीकरोति। तद्वत् पच् धातोः सर्वेपि कालाः अर्थाः। यदि लट् लकारः तर्हि लट् लकारः सर्वेषु कालेषु सर्वानां कालानां मध्ये सर्वानां कालानां मध्ये एकं कालं द्योतयति, हैलैट् करोति। कः? लट् लकारः। तच्च वर्तमानत्वादि लडादिभिः द्योत्यते। क्रिया सामान्यवाचकस्य तद्विशिष्टे लक्षणायां लडादेः तत् तात्पर्यग्राहकत्वेन उपयोगात्। सः वदति तर्हि पच् धातुः किं करोति इत्युक्ते पच् धातोः कः अर्थः, पच् धातोः वाच्यार्थः कः इति पृष्टे कालविशिष्टः व्यापारः। कथं? कालविशिष्टः पच् धातोः कालविशिष्टः अधिश्रयणात् यधश्रयणान्तो व्यापारः। कालविशिष्टः इत्युक्ते कालाः त्रयः सन्ति, केन कालेन विशिष्टः इति वक्तव्यं किल? तद् वदति वा? न तद् न वदति। इत्युक्ते धातुः कालसामान्यं बोधयति, न तु कालविशेषं। कालसामान्यम् इत्युक्ते ஏதோ ஒரு நேரண்டா, அவன் வந்தானா, அவன் வந்துட்டு போயிட்டானா, வந்தான்னு சொன்னால் என்னடா சும்மா வந்துட்டானா தஸ்ய ஆகமனமேவ தியோத்தியதே. அந்த காலத்தை நாம் விவக்ஷ பண்ணலாம். நான் வந்துட்டான்னு எது, இனிமேல் தான் வரப்போகிறான், வந்துட்டான்னு எப்படி சொல்லியடே, அவனுடைய வருகையை மட்டும் புரிஞ்சுக்கோ. இந்த காலத்தை நீ நம்ம எப்படி விவகாரம் பண்ணுவோம், நம்ம யோசிச்சு பாருங்கள். तद्वत् धातोः कालसामान्यः एव अर्थः, कालसामान्यविशिष्टः व्यापारः अर्थः। कालविशेषः केन बोध्यते, केन द्योत्यते इत्युक्ते किं कारणम् அப்படின்னா இந்த தாத்துவுக்கு 3 காலமும் தான் அர்த்தம். அப்போ விசிஷ்ய ஒரு காலம் அர்த்தம். ஏன் தெரியுமா மாட்டிக்கல? ஆம், சத்தியம். इदानीं तावत् पच् धातोः वर्तमानकालविशिष्टः पाकव्यापारः अर्थः நீ சொல்லிட்டான்னு வச்சுக்கோ, உன் குறவளையை கப்புன்னு பிடிச்சிருவான். यदि धातोः वर्तमानकालविशिष्टः व्यापारः अर्थः तर्हि लट् किमर्थः, लट् त्यज्यतां मौन. அப்போ நீ பச்சுன்னு சொன்னாலேயே சமைக்கிறான்னு அர்த்தம் வந்துடுவேன்னு வருவான். அதுக்காக தான் நம்ம கால சாமானியம்னு ஒரு டெக்னிக் போட்டான். क्रिया सामान्यवाचकस्य क्रिया सामान्यवाचकः कः? धातुः तद्विशिष्टे लक्षणायां तद्विशिष्टेन न क्रिया कालविशिष्टे அது எப்படின்னு லக்ஷணையா. அப்போ தாத்து என்ன பண்ணுன்னார், धातुட்ட ரெண்டு धातौ तावत् द्वौ व्यापारौ स्तः. एकः अभिधा व्यापारः, एकः लक्षणा व्यापारः. धातुः स्वनिष्ठ अभिधा व्यापारेण किं करोति इत्युक्ते कालसामान्यविशिष्ट व्यापारं बोधयति. स एव धातुः स्वनिष्ठलक्षणाव्यापारेण वर्तमानकालविशिष्टव्यापारं बोधयति. बुझा? परन्तु यदि धातुः स्वनिष्ठलक्षणाव्यापारेण वर्तमानकालविशिष्टं व्यापारं बोधयेत् तदर्थं कश्चन द्योतकः अपेक्ष्यते. स एव द्योतकः लट्लकारः. நீங்கள் என்ன சுவாமின்னு எப்போ பண்ணுவீங்க? லட்லகாரம் பக்கத்தில் இருந்ததுன்னா यदि लट्लकारः समीपे विद्यते तदानीम् अहं किं करोमि, वर्तमानकालविशिष्टं पाकव्यापारं बोधयामि. अन्यथा सामान्यकालविशिष्टं व्यापारं बोधयामि. पुरिஞ்சுதா? क्रिया सामान्यवाचकस्य धातोः तद्विशिष्टे कालविशिष्टे क्रियाविशेषे लक्षणायां यदि लक्षणया बोधकत्वं लडादेः तात्पर्यग्राहकत्वेन तर्हि तात्पर्यं ग्राहयति. अन्यत्र धातोः तावत् तात्पर्यम् अन्यथा विद्यते. इदानीम् इत्युक्ते लट्लकारस्य सन्निधौ धातोः कुत्र तात्पर्यं विद्यते इत्युक्ते कुत्र धातोः तात्पर्यं विद्यते इत्युक्ते वर्तमानकालविशिष्टव्यापारे तात्पर्यं विद्यते. इत्येवं रूपेण तात्पर्यग्राहकाः भवेयुः लडादयः. एवञ्च तात्पर्यग्राहकत्वेन एतेषाम् उपयोगः भवत्येव. एतैः उपयोगः एव नास्ति इति न वक्तव्यं. कैः?
लडादिभिः उपयोगः एव नास्ति इति न उपयोगः अस्ति तात्पर्यग्राहकत्वेन एतेषाम् उपयोगः लक्षणया बोधकत्वेन लक्षणया लक्षकत्वेन उपयोगः कस्य धातोः अन्वयव्यतिरेकाभ्यां तद्रूपम् अयम् एकः पक्षः एतावत्पर्यन्तम् एकः अन्यः पक्षः कः इत्युक्ते यत्र यत्र लडादयः श्रूयन्ते तत्र एव अस्माकं वर्तमानादिकालानां बोधः भवति यदि लकाराः न सन्ति तर्हि वर्तमानादिकालानां बोधः न भवति यदि वर्तमानादिकालानां बोधः स्यात् आख्यातवाच्यत्वेन तर्हि एतेषां प्रयोगः स्यात् तर्हि अन्वयव्याप्तिं व्यतिरेकव्याप्तिं च आधारीकृत्य यदि आलोचयामः तर्हि लकाराणां वाच्यार्थाः एव वर्तमानादिकालाः इति स्वीकुर्वन्तु किमर्थम् एतेषां तात्पर्यग्राहकत्वं किल यदि वर्तमानकालः अपेक्षते तर्हि लकाराः लकाराः अवश्यं भवेयुः यदि लकाराः न भवेयुः तर्हि वर्तमानादिकालानां धातुनिष्ठत्वेन बोधकत्वं धातु किं परिच्छेदकत्वेन बोधः नैव भवति तर्हि लकाराणां वाच्यार्थः इत्येव स्वीकरोतु किमर्थम् एतेषां लकाराणां स्तरः न्यूनीक्रियते एते न वाचकाः अपि तु द्योतकाः तात्पर्यग्राहकाः किमर्थं तत् अतः एते वाचकाः एव इति अङ्गीक्रियताम् इति एकः पक्षः अन्वयव्यतिरेकाभ्यां कारणाभ्यां तद्रूपं लडादिवाच्यमेव विद्यते तद्रूपम् इत्युक्ते तत्र धात्वर्थव्यापार परिच्छेदकत्वेन धात्वर्थव्यापार अवच्छेदकत्वेन वर्तमानादिकालाः कथं सन्ति इत्युक्ते लडादिवाच्यत्वेन एव सन्ति अन्यथा प्रत्ययानां वाचकत्वविलोपापत्तिः किं कारणम् इत्युक्ते प्रत्ययाः वाचकाः इति एकः पक्षः प्रत्ययाः द्योतकाः इति एकः पक्षः यदि सर्वथा एते लकाराः द्योतकाः एव इति यदि अङ्गीकुर्मः तर्हि अन्यः पक्षः बाधितः स्यात् कः अन्यः पक्षः प्रत्ययाः वाचकाः एवञ्च तस्य पक्षस्य यदि बाधः न स्यात् तर्हि अयमपि एकः पक्षः स्वीक्रियताम् एते वाचकाः इति अन्यथा प्रत्ययानां वाचकत्वविलोपापत्तिः इत्यपि पक्षान्तरम् एतावत्पर्यन्तं लट् लकारस्य अर्थः निरूपितः इतः परं लिडर्थः समापयामः श्रीगुरुभ्यो नमः।